शनि अष्टोत्तर शतनामावली। ओम शनैश्चराय नमः। ओम शांताय नमः। ओम सर्वाभीष्टप्रदायिने नमः। ओम शरण्याय नमः। ओम वरेण्याय नमः। ओम सर्वेशाय नमः। ओम सौम्याय नमः। ओम सुरवंजाय नमः। ओम सुरलोकविहारिणे नमः। ओम सुखासनोपविष्टाय नमः। ओम सुंदराय नमः। ओम घनाय नमः। ओम घनरूपाय नमः। ओम घनाभरणधारिणे नमः। ओम घनसारविलेपाय नमः। ओम खज्वाताय नमः। ओम मंदाय नमः। ओम मंदचेष्टाय नमः। महनीय गुणात्मने नमः। ओम अच्च पावनपादाय नमः। ओम महेशाय नमः। ओम छायापुत्राय नमः। ओम सर्वाय नमः। ओम सरतूनीरधारिणे नमः। ओम चरस्थिरशोभाय नमः। ओम चंचलाय नमः। ओम नीलवर्णाय नमः। ओम नित्याय नमः। ओम नीलांबसनिभाय नमः। ओम नीलांबरविभूषाय नमः। ओम निश्चलाय नमः। ओम वरेण्याय नमः। ओम विद्रूपाय नमः। ओम विरोधाधारभूमये नमः। ओम वेदस्पदस्वभावाय नमः। ओम वज्रदेहाय नमः। ओम वैराग्यदाय नमः। ओम वीराय नमः। ओम वीतरोगभयाय नमः। ओम विपत्परम्परेशाय नमः। ओम विश्ववंजाय नमः। ओम क्रोध्रवाहनाय नमः। ओम गूढ़ाय नमः। ओम कूर्मांगाय नमः। ओम कुरूपिणे नमः। ओम कुचिदाय नमः। ओम गुणाजच्छाय नमः। ओम गोचाराय नमः। ओम अविद्यामूलनाशाय नमः। ओम विद्याविद्यस्वरूपिणे नमः। ओम आयुष्कारणाय नमः। ओम आपदुद्रे नमः। ओम विष्णुभक्ताय नमः। ओम वशिने नमः। ओम विविधागमवेदिने नमः। विधिस्तुताय नमः। ओम वंजाय नमः। ओम विरूपाक्षाय नमः। ओम वरिष्ठाय नमः। ओम गरिष्ठाय नमः। ओम वज्रांकुशधराय नमः। ओम वरदाय नमः। ओम अभयहस्ताय नमः। ओम वामनाय नमः। ओम ज्येष्ठापत्नी समेताय नमः। ओम श्रेष्ठाय नमः। ओम अमितभाषिणे नमः। ओम काष्ठोघनाकाशाय नमः। ओम अमितभाषिणे नमः। ओम आर्यपुष्टिदाय नमः। ओम स्तुताय नमः। ओम स्तोत्रगम्याय नमः। ओम भक्तिवश्याय नमः। ओम भानवे नमः। ओम भानुपुत्राय नमः। ओम भव्याय नमः। ओम पावनाय नमः। ओम धनुर्मंडलसंस्थाय नमः। ओम धनदाय नमः। ओम धनुष्मते नमः। ओम तनुप्रकाशदेहाय नमः। ओम तामसाय नमः। ओम शेषजनवंजाय नमः। ओम विशेषफलदाय नमः। ओम वशीकृतजनेशाय नमः। ओम पशूनां पते नमः। ओम केचराय नमः। ओम खगेशाय नमः। घननीलाम्भ्राय नमः। ओम काठिन्यमानसाय नमः। ओम आरण्यगण्यस्तुताय नमः। ओम नीलचित्राय नमः। ओम नित्याय नमः। ओम निर्गुणाय नमः। ओम गुणात्मने नमः। ओम निरामयाय नमः। ओम वंजाय नमः। ओम वंदनीयाय नमः। ओम धीराय नमः। ओम दिव्यदेहाय नमः। ओम दीनार्थे हरणाय नमः। ओम दैन्यनाशकराय नमः। ओम आर्यजनगण्याय नमः। ओम कामक्रोधकराय नमः। ओम कलत्रपुत्रशत्रुकारणाय नमः। परिपोषितभक्ताय नमः। ओम परिभीतिहराय नमः। ओम भक्तसङ्गमनोभीष्टफलदाय नमः। ओम श्री शनैश्चराय नमः। ఇది శని అష్టోత్తర శతనామావళి సమాప్తం.